नमस्ते रुद्रभङ्गबहुतो सजिषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः जातजिषः शिवतमा शिवम् बभूवते नमः शिवाजरव्याजातपदयानो रुद्रमृडया नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बराय त्रिपुरान्तकाय त्रिकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः ॐ नमः सोमाय च रुद्राय च नमः साम्राय कारुणाय च नमः शङ्काय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हम्रे च हरिये च नमो वृक्षेभ्यो हरियेभ्यो नमः कालाय नमः शम्भवे नमो भवे च नमः शङ्कराय च मयस्कराय च ॐ नमः शिवाय च शिवतराय